धन्या धन्यागतिर्हगिरां देवि कामाक्षि यन्मे धन्या धन्यागतिर्हगिरां देवि कामाक्षि यन्मे निन्द्यां भिन्द्यात् सपदि जडितां कल्मषादुन्मिषन्ति निन्द्यां भिन्द्यां सपदि जडितां कल्मषादुन्मिषन्ति साध्वी माध्वीरस मधुरता भञ्जिनी मञ्जुरितिः साध्वी माध्वीरस भञ्जिनी मञ्जुरितिः वाणी व्रेणी झटिति वृणुतात् स्वर्धुनिस्पर्धिनी मां वाणी व्रेणी झटिति वृणुतात् स्वर्धुनिस्पर्धिनी मां यस्य वाटीहृदयकमलं कौसुमी योगभाजां यस्य वाटीहृदयकमलं कौसुमी योगभाजां यस्याः पीठी सतत शीकरैर्माकरं दैः यस्याः पीठी सतत शिशिरा शीकरैर्माकरं यस्याः पेटी श्रुतिपरिचलन् मौळिरत्नस्य काञ्ची यस्याः पेटी श्रुतिपरिचलन् मौळिरत्नस्य काञ्ची सा मे सोमाभरणमहिषी साधयेत् सा मे सोमाभरणमहिषी साधयेत्काङ्क्षितानि एका माता सकलजगता मेयुषि ध्यानमुद्राम् एक माता सकलजगता मेयुषि ध्यानमुद्राम् एकाम्राधीश्वरचरणयोरेकतानां समिन्धे एकाम्राधीश्वरचरणयोरेकतानां समिन्धे ताटं ताम्रकर्णप्रदेशा ताटं कोद्यन् ताम्रकर्णप्रदेशा तारुण्यश्रीस्तभकितरु तापसीकापिबाला। तापसी कापि बाला तारुण्यश्रीस्तभकितरु च तापसि कापि बाला दन्ता दन्तिप्रकटनकरी दन्तिभिर्मन्दयानैः दन्ता दन्तिप्रकटनकरी दन्तिभिर्मन्दयानैः मन्दाराणां मदपरिणतिं मध्नति मन्दहासैः मन्दाराणां मदपरिणतिं मध्नति मन्दहासैः अङ्कुराभ्यां मनसि जतरोरं जतोरं किचाभ्याम् अङ्कोराभ्यां मनसि जतरोरं किरा कुचाभ्याम् अन्तः काञ्ची स्फुरति जगता मादिमा कापि माता अन्तः काञ्ची स्फुरति जगता मादिमा कापि माता त्रयं बककुटुम्बिनीं त्रिपुरसुन्दरीमिन्दिरां त्रयं बककुटुम्बिनीं त्रिपुरसुन्दरीमिन्दिरां पुलिन्दपतिसुन्दरीं त्रिपुरभैरवीं भारतीम् पुलिन्दपतिसुन्दरीं त्रिपुरभैरवीं भारतीं मतङ्गकुलनायिकां महिषमर्दनीं मातृकां मतङ्गकुलनायिकां महिषमर्दनीं मर्दनीं मातृकां मर्दनी भजन्ति विबुधोत्तमा विहृतिमेव कामाक्षिते भजन्ति भणन्ति विबुधोत्तमा विहृतिमेव कामाक्षिते महामुनिमनोनटी महितरं यकम्पातटी महामुनिमनोनटी महितरं यकम्पातटी कुटीरकविहारिणि कुटिलबोधसंहारिणी कुटीरकविहारिणि कुटिलबोधसंहारिणी सदा भवतु कामिनी सकल देहिनां स्वामिनी सदा भवतु कामिनी सकलदेहिनां स्वामिनी कृपातिशयकिङ्करी मम विभूतये श्याङ्करी कृपातिशयकिङ्करी मम विभूतये शाङ्करी जडा प्रकृतिनिर्धना जनविलोचनारुं तुदा रुन्तुदा जडाः प्रकृतिनिर्धना जन विलोचना रुन्तुदा नराजननिवीक्षणां क्षणमवाप्यकामाक्षिते नराजननिवीक्षणां क्षणमवाप्यकामाक्षिते वचस्सु मधुमाधुरीं प्रकटयन्ति पौरन्दरी वचस्सु मधु माधुरी प्रकटयन्ति विभूतिषु बिडम्बनां वपुषि मान्मधिं प्रक्रिया विभूतिषु बिडम्बनां वपुषि मान्मधिं प्रक्रियां घनस्तन तट चञ्चली घनस्तन ुलीचञ्चली कृतत्रिपुरसासना सुजनशीलितोपासना कृतत्रिपुरसासना सुजनशीलितोपासना दृशो दृशोसरणिमस्नुते मम कदा नु काञ्चीपुरे दृशोसरणिमस्नुते मम कदा नु काञ्चीपुरे परापरमयोगिनां मनसि चित्कला पुष्कला परापरमयोगिनां मनसि चित्कला पुष्कला कवीन्द्रहृदये चरी परिगृहीत काञ्चीपुरी कवीन्द्रहृदये चरी परिगृहीत काञ्चीपुरी निरूढकरुणाचरि

मम दृशोस्तु नेदीयसी महागुणगरीयसी मम दृशोस्तु नेदीयसी धनेन न रमामहे खलजानान्न सेवामहे धनेन न रमामहे खलजानान्न सेवामहे न चापलमयामहे भवभयान्न दूयामहे न, दूया न चापलमयामहे भवभयान्न दूयामहे स्थिरां तनुमहेतरां मनसि किं च काञ्चीरता स्थिरां तनुमहेतरां मनसि किं च काञ्चीरत चरणपल्लवोपासनाम् स्मरान्तककुटुम्बिनी चरणपल्लवोपासना सुराः परिजना वपुर्मनसि जाय वैरायते सुराः परिजना वपुर्मनसि जाय वैरायते त्रिविष्टपनितं विनी कुचतटी च केळिगिरिः त्रिविष्टपनितं विनीकुचतटी च केळिगिरिः गिरिसुरभयो वयस्तरुणिमा दि दरिद्रस्य वा गिरिसुरभयो वयस्तरुणिमा दरिद्रस्य वा कटाक्षसरणौ क्षणं कामाक्षिते टाक्षसरणौ क्षणं निपतितस्य कामाक्षिते पवित्रय जगत्रयी विबुधबोधजीवातुभिः पवित्रय जगत्रयी विबुधबोधजीवातुभिः पुरत्रय विमर्दिनः पुलककञ्चुलीदायिभिः पुरत्रय विमर्दिनः पुलककञ्चुलीदायिभिः भवक्षयविचक्षणैर्व्यसन मोक्षणैर्विक्षणैः भवक्षयविचक्षणैर्व्यसन मोक्षणैर्वीक्षणैः निरक्षरशिरोमणिं करुणयैव कामाक्षि मां निरक्षरशिरोमणिं करुणयैव कामाक्षि माम् कदा कलितखेलनः करुणयैव काञ्चीपुरे कदा कलितखेलनः करुणयैव काञ्चीपुरे कलायमुकुळत्विषः शुभकदं बूर्णाङ्कुरा कलायमुकुळ कविजनेषु ते बन्धुरा पयोधरभरालसा कविजनेषु ते बन्धुरा पचेलिमकृपारसा मा परिपतन्ति मार्गे दृशो पचेळिमकृपारसा मा परिपतन्ति मार्गे दृशो अशोध्यमचलोद्भवं मा हृदयनन्दनं देहिनाम् अशोध्यमचलोद्भवं हृदयनन्दनं देहिनां अनर्घमधिकां चि किमपि रत्नमुद्योतते अनर्घमधिकां च किमपि रत्नमुद्योतते अनेन समलं कृता जयति शङ्कराङ्कस्थली अनेन समलं कृता जयति शङ्कराङ्कस्थली कदास्य मम मानसं व्रजति पेटिका विभ्रमं कदास्य मम मानसं व्रजति पेटिका विभ्रमं परामृतरसप्लुता जगति नित्यमन्तश्चरी परामृतरसप्लुता जगति नित्यमन्तश्चरी नृणामपि बहिश्चरी परमसंविदेकात्मिका नृणामपि बहिश्चरी परमसंविदेकात्मिका महद्भिरपरोक्षिता सततमेव काञ्चीपुरे महद्भिरपरोक्षिता सततमेव काञ्चीपुरे ममान् मतिर्मनसि भातु माहेश्वरि ममान् मतिर्मनसि भातु माहेश्वरि तमो विपिनधाविनं सततमेव काञ्चीपुरे तमो विपिनधाविनं सततमेव काञ्चीपुरे विहाररसिका परा परम संविदुर्वीरुहे विहार रसिका परा परम कटाक्षनिगलैर्दृढं हृदय दुष्टदन्तावलम् कटाक्षनिगलैर्दृढं हृदय दुष्टदन्तावलं चिरं नयतु मामकं त्रिपुरवैरिसीमन्ति चिरं नयतु मामकं त्रिपुरवैरिसीमन्ति त्वमे वसति चण्डिका त्वमिह देवि चामुण्डिका त्वमे वसति चण्डिका त्वमिह देवि चामुण्डिका त्वमेव परमातृका त्वमपि रूपिणी त्वमेव परमातृका त्वमसि योगिनी रूपिणी त्वमेव किल साम्भवी त्वमसि कामकोटिजया त्वमेव किल साम्भवी त्वमसि कामकोटिजया त्वमेव विजया त्वयि त्रिजगदम्बकीं ब्रूमहे त्वमेव विजया त्वयि त्रिजगदं वकीं ब्रूमहे परे जननि पार्वति प्रणतपालिनी परे जननि पार्वति प्रणतपालिनी प्रातिभप्रदात्रिपरमेश्वरि त्रिजगदाश्रिते शाश्वते प्रातिभप्रदा त्रिपरमेश्वरि त्रिजगदाश्रिते शाश्वते त्रियं बककुटुम्बिनि त्रिपदसङ्गिनि त्रिक्षणे त्रियं बककुटुम्बिनि त्रिपदसङ्गिनि त्रिक्षणे त्रिशक्तिमयि वीक्षणं मयिनि देहि कामाक्षिते त्रिशक्तिमयि वीक्षणं मयिनि देहि कामाक्षिते मनो मधुकरोत्सवं विदधति मनीषाजुषां मनो मधुकरोत्सवं विदधति मनीषाजुषां स्वयं प्रभव वैखरी पिपिनवेदि विने स्वयं प्रभवैखरी विपिनवेदिकालं विनी सदा शिशिरिता कृपा मधुरसेन कम्पातटे सदा शिशिरिता कृपा मधुरसेन कम्पातटे चराचरविधायिनि चरति कापि चिन्मञ्जरी चराचरविधायिनि चरति कापि चिन्मञ्जरी कलावति कलादृतो मुकुट सीम्नि लीलावती कलावति कला दृतो मुकुट सीम्नीीलावती महेश्वरे भुवनमोहने भास्वती स्पृहावती महेश्वरे भुवनमोहने भास्वती प्रभावति रमे सदा महितरूपशोभावती भावति प्रभावति रमे सदा महितरूपशोभावती भावति परे सतां गुरुकृपाम्बुधारावती त्वरावति परे सतां गुरुकृपाम्बुधारावति वयैव वा जगदम्बया भुवनमण्डलं सूयते त्वयैव जगदम्बया भुवनमण्डलं सूयते त्वयैव करुणार्द्रया तदपि रक्षणं नीयते त्वयैव करुणार्द्रया तदपि रक्षणं नीयते त्वयैव खरकोपया नयनपावके हूयते त्वयैव खरकोपया नयन पावके हूयते त्वयैव किल नित्यया जगति सन्ततं स्थीयते त्वयैव किल नित्यया जगति सन्ततं स्थीयते चराचर जगन्मयीं सकलहृन्मयीं चिन्मयीं चराचर जगन्मयीं सकलहृन्मयीं चिन्मयीं गुणत्रयमयीं जगत्रयमयीं त्रिधामामयीं गुणत्रयमयीं जगत्त्रयमयीं त्रिधामामयीं परा परमयीं सदा दश दिशां परापरमयीं सदा दश दिशां निशाहर्मयीं परां सतत मनसि चिन्मयीं शीलये परां सतत मनसि चिन्मयीं शीलये जय जगदम्बिके हरकुटुम्बिनि नेत्ररुचा ಜಯ ಜಗದಿಕೇ ಹರಕುಟು ನಿತ್ರ ಋಚಿತಶರದೇ ಖನಬಿಡಂಬಿಶರುಚಿತಶರದನಬಿಡಿಕೇಶರು ಪರಮವಲಂಬ ಪರೂಪಧರೆ ಪರಮವಲಂಬ पररूपधरे मम गत संविदो झडिमडंबरताण्डविनः मम गत संविदो झडिमडंबरताण्डविनः भुवनजननिभूषा भूतचन्द्रे नमस्ते भुवनजननिभोषा भूतचन्द्रे नमस्ते कालुषसे मणिकं पातिर नमस्ते कालुषसे मणिकं पातिर नमस्ते निखिलनिगमवेद्ये नित्यरूपे नमस्ते निखिलनिगमवेद्ये नित्यरूपे नमस्ते पारशिवमयि पासच्छेदहस्ते नमस्ते पारशिवमयि पासच्छेदहस्ते नमस्ते क्वणत्काञ्ची काञ्ची पुरमणि क्वणत्काञ्ची काञ्ची पुर मणिविपञ्चीलयझ शिरः कं पाकं पावसतिरनुकं पाजलनिधिः शिरः कं पाकं पावसतिरनुकं पाजलनिधिः घनस्य मास्यामा कठिनकुचसी मामनसि मे घनस्या मास्यामा कठिनकुचसी मे मृगाक्षी कामाक्षी हरनटन साक्षी विहरतां मृगाक्षी कामाक्षी हरनटन साक्षी विहरतां समरविजयकोटी विजयकोटी साधकानन्दधाटी समरविजयकोटी साधकानन्दधाटी ಮೃದು ಗುಣಮಣಿಪೇಟಿ ಮುಖ್ಯ ಕಾಧಂ ಬವಾಟಿ ಮೃದುಗುಣಮಣಿಪೇಟಿ ಮುಖ್ಯ ಕಾಧಂ ಬವಾಟಿ ಮುನಿನುತ ಪರಿಪಾಟಿ ಮೋಹಿ ತಾಜಾಂಡೋಟಿ ಮುನಿನುತ ಪರಿಪಾಟಿ ಪರಮ ಶಿವ ವಧೂಟಿ ಪಾತು ಮಾಂ ಕಾಮಕೋಟಿ परमशिवधूटी पातु मां कामकोटि यमं परवरप्रदं प्रकृतिपेशलं पावनम् एमं परवरप्रदं प्रकृतिपेशलं पावनं परापरचिदाकृति परचिदाकृति प्रकटनप्रदीपायितम् परा परचिदा प्रकटनप्रदीपायितं स्तवं पठति नित्यदा मनसि भावयन् अम्बिकां स्तवं पठति नित्यदा मनसि भावयन्नाम्बिकां जपैरलमलं मखैरधिक देहसं शोषणैः जपैरलमलं मखैरधिक देहसं इति श्रीमोकपञ्चसत्यां स्तुतिशतकं सम्पूर्णम्